सुमुखी अथवा मातंगी कवचम्। श्रीगणेशाय नमः। श्रीपार्वती उवाच देवदेव महादेव सृष्टिसंहारकारक मातंग्याः कवचं ब्रूहि यदि स्नेहोऽस्ति ते मयि। शिव उवाच अत्यन्तगोपनं गुह्यं कवचं सर्वकामदं तव प्रीत्या मया ख्यातं नान्येषु कथ्यते शुभम्। शपथं कुरु मे देवी यदि किञ्चित् प्रकाशसे अनया सदृशी विद्या न भूता न भविष्यति। ध्यानम् शवासानां रक्तवस्त्रां युवतीं सर्वसिद्धिदाम् एवं ध्यात्वा महादेवीं पठेत् कवचम् उत्तमम्। कवचम् आरम्भम्। उच्छिष्टं रक्षतु शिरः शिखां चण्डालिनी ततः सुमुखी कवचं रक्षे देवी रक्षतु चक्षुषी। महापिशाचिनी पायान्नासिकां हि सदावतु तः पातु कण्ठदेशं मे तः पातु हृदयं तथा। तो भुजौ बाहुमूले च सदा रक्षतु चण्डिका ऐं च रक्षतु पादौ मे सौः कुक्षिं सर्वतः शिवा। ऐं ह्रीं कटिदेशं च आं ह्रीं सन्धिषु सर्वदा। ज्येष्ठमातङ्ग्य गुल्मे अङ्गुल्यग्रे नमामि च। उच्छिष्ट चाण्डाली मां पातु त्रैलोक्यस्य वशङ्करी। शिवे स्वाहा शरीरं मे सर्वसौभाग्यदायिनी। उच्छिष्ट चाण्डाली मातङ्गी सर्ववशङ्करि नमः। स्वाहा स्तनद्वयं पातु सर्वशत्रुविनाशिनी। फलश्रुतिः अत्यन्तगोपनं देवी देवैरपि सुदुर्लभं। भ्रष्टेभ्यः साधकेभ्योऽपि द्रष्टव्यं न कदाचन। दत्तेन सिद्धिहानिः स्यात् सर्वथा न प्रकाश्यताम्। उच्छिष्टेन बलिं दत्त्वा शनो वा मङ्गले निशि। रजस्वलाभगं स्पृष्ट्वा जपेन्मत्रं च साधकः। रजस्वलाया वस्त्रेण होमं कुर्यात् सदा सुधीः। सिद्धिविद्या इतो नास्ति नियमो नास्ति कश्चन। 8सहस्रं जपेन्मन्त्रं दशांशं हवनादिकम्। भूर्जपत्रे लिखित्वा च रक्तसूत्रेण वेष्टयेत्। प्राणप्रतिष्ठा मन्त्रेण जीवन्यासं समाचरेत्। स्वर्णमध्ये तु संस्थाप्य धारण्येक्ष क्षिणेकरे सर्वसिद्धिर्भवत्येस्य अचिरात् पुत्रवान् भवेत्। स्त्रीभिर्वामकरे धार्यं बहुपुत्रा भवेत् तदा। वन्द्ये वा काकवन्द्या वा मृतुवत्सा च साङ्गना। जीवद्वत्सा भवेत् सापि समृद्धिर्भवति ध्रुवम्। शक्तिपूजां सदा कुर्याच्चि वा बलिं प्रदापयेत्। इदं कवचम् अज्ञात्वा मातङ्गी यो जपेत् सदा तस्य सिद्धिर्न भवति पुनश्चरणलक्षतः। इति श्री रुद्रयामाले तन्त्रे मातङ्गी सुमुखी कवचं समाप्तम्।